भगवते वासुदेवाय नमः। ॐ विश्वं विष्णुवषट्कारो भूतभव्य भवत प्रभु भूतकृत भूतभृत्त भाव भूतात्मा भूतभावनः। भूतात्मा परमात्मा च मुक्तानां परमं गतिः अव्ययः पुरुष साक्षी क्षेत्रज्ञो अक्षरेव च। योगो योगविदान्नेता प्रधान पुरुषेश्वरः नारसिंह वपुः श्रीमान् केशवः पुरुषोत्तमः। सर्वः शर्वः शिवः स्थाणु भूतादिनिधि अव्ययः संभवो भावनो भर्ता प्रभवः प्रभु ईश्वरः स्वयंभू शम्भुआदित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः। अप्रमेयो ऋषिकेशः पद्मनाभो अमर प्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्ठः स्थविरो ध्रुवः। अग्राह्यः शाश्वतः कृष्णो लोहिताक्ष प्रतर्दनः प्रभूतः त्रिककुबधाम पवित्रं मङ्गलं परम्। ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रम अनुत्तमो दुराधर्षः कृतज्ञः कृतियात्मवान्। सुरेश शरणं शर्म विश्वरेताः प्रजाभव अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादि अच्युतः वृषा कपीयमे आत्मा सर्वयोग विनिःसृतः। वसुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभुरु विश्वयोनिः शुचिश्रवा ममृतः शाश्वतः स्थाणु वरारो महातपाः। सर्वगः सर्वविद्भानु विश्वक्सेनो जनार्दनः वेदो वेदवित् अव्यङ्गो वेदाङ्गो वेदवित् कवि मौकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूह चतुर्दंष्ट्रः चतुर्भुजः। जिष्णु भोजनं भोक्ता सहिष्णु जगदादिजः अनघो विजयो जेता विश्वयोनि पुनर्वसुः उपेन्द्रो वामन
प्रांशु अमोघ शुचिर्जितः अतीन्द्र संग्रह सर्गो धृतात्मा नियमो यमः वेद्यो वेद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धि महावीर्यो महाशक्ति महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महाद्रिधृक् महेश्वासो महीभर्ता श्रीनिवास सताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पति मरीचिदमनोहस सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंह सनधाता सन्धिमान् स्थिरः अजो दुर्मर्षण शास्ता विश्रुतात्मा सुरारिः गुरुतमो धाम सत्य सत्य पराक्रमः निमिषो निमिषस्रग्वी वाचस्पति उदारधिः अग्रणी ग्रामणि श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अहः संवर्तको वह्नि अनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृक् विश्वभूक् विभुः सत्कर्ता सकृतः साधु जह्नुनारायणो नरः असंख्येयो अप्रमेयात्मा विशिष्ट शिष्टकृत् शुचिः सिद्धार्थ सिद्ध संकल्प सिद्धिदः सिद्धिसाधनः वृषाहि वृषभो विष्णु वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महिद्रो वसुदो वसु नैकरूपो बृहदरूपः शिपिविष्ट प्रकाशनः तेजोद्युतिधर प्रकाश आत्मा प्रतापनः स्पष्टक्षरो मंत्र चंद्रांशु भास्कर द्युतिः अमृतांशुद्भवो भानु शशबिन्दु सुरेश्वरः औषधं जगतः सेतु सत्य धर्म पराक्रमः भूत भव्य भवत्नाथ पवनः पावनो अनलः कामः कामकृत कांत काम कामप्रद प्रभु युगादिकृत युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजित् अनन्तजित् इष्टो विशिष्ट शिष्टेष्ट शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत कर्ता विश्वबाहो महीधरलः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपामनिधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानु आदिदेवः पुरन्दरः अशो
त्रिलोकतारणतारः शूरः शौरी जनेश्वरः अनुकूलशतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभो अरविन्दाक्ष पद्मगर्भः शरीरभृत आहरधिरिद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शर्भो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणु प्रमाणं बीजमव्ययम् अर्थो अनर्थो महाकोशो महाभोगो महाधनः अनिरगण्डस्थविष्ठो अभूर्धर्मयूपो महामखः नक्षत्रनेमि नक्षत्री क्षमा क्षामः समीहनः यज्ञइज्यो महेज्यश्च क्रतुः सत्रं सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो जायमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरोजित क्रोधो वीरबाहुर्विदारणः स्वापन स्ववशो व्यापी नैकात्मानेकतरमकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वर धर्मगुभ धर्मकृद् धर्मी सदसच्चरम् अक्षरम् विज्ञाता सहस्रक्षो विधाना प्रकरक्षयिः यभस्तिरीमि सत्पस्खसिंहतूकमनेश्वरः आविदेवो महादेवो देवशो देवभृदपुरुः तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो अमृतपः सोमः पुरुजितपुरुषोत्तमः विनयो जय सत्यसन्धो दाशारः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो अमित विक्रमः अम्भो निधिरनन्तात्मा महोदधिशयो अन्तकः अजो महारः स्वाभाव्योजितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपत्तस्त्रिदिशाध्यक्षो महाशृङ्ग कृतान्तकृत महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गम्भीरो गहनो गुप्तश्च मृगदाधरः वेधास्वाङ्गोजितः कृष्णो दृढः सन्तर्षणो अच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दे वनमाली हलायुधः आदित्यो ज्योतिरादित्य
सत्यः सहिष्णुः गतिसत्तमः सुधन्वा खण्डपरशुर्दारुणो द्रविणप्रदः दिवि स्पृक् सर्वदृक्व्यासो वाचस्पति अयो निजः त्रिशामासामगः सामनिर्वाणं भेषजं भिषक् संन्यासकृच्छमशान्तो निष्ठा शान्तिः परायणम् शुभाङ्गः शान्तिदः स्रष्टः कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेपाक्षेमकृत् शिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वर विजितात्मा विधयात्मा सत्कीर्तिश्छिन्न संशयः उदीर्णः सर्वत चक्षुर्निशः शाश्वतः स्थिरः भूषयो भूषणो भूतिर्विशोक शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरतः प्रद्युम्नो मितविक्रमः वीरशौरी शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशिहा हरिः कामदेव कामपालः कामी कान्तः कृतागमः अनिर्देशव पुर्विष्णु वीरो अनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्मो ब्रह्महोर्धनः ब्रह्मविद ब्रह्मरो ब्रह्मी ब्रह्मद्धा ब्रह्मणप्रियः महात्मा महाधर्मा महातेजा महोरगः महाप्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यकीर्तिर्नाम मनोजवस्तीर्थकरो वसुरेता वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठ सन्निवासः सुयामुनः भूतावासो वासुदेव सर्वासु निलयो अनिलः दर्पः दर्पदो दृप्तो दुर्धरो अथा पराजितः विश्वमूर्ति महामूर्ति कीर्तमूर्ति गमूर्तिमान
मूर्तिरव्यक्तः शतमूर्तिः शतानन एको नैकः सवः कः किन्यत् तत्तत्त्वमनुत्तमम् योगबन्धु योगनाथमानागवोपवत्सलः सुवर्णो वर्णो हेमांगो वरांग चंदनांगदे वीरहा विषमः शून्यो कृताशिर चलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृषो द्युतिधरः सर्वशस्त्रभृतांवरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्ति चतुर्बाहु चतुर्व्यूह चतुर्बलः चतुरात्मा चतुर्भाव चतुर्वेदविदेकपात समावरतो अनिवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकसारंगः सुतन्तुस्तन्तु वर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गिजयन्तः सर्ववीजजै सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो अनिलः अमृतांशो अमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः न्यग्रोधो आदुम्बरो अश्वत्थचाणुरान्ध्रनिषूदनः सहस्रार्चिः सप्तजिह्वः सप्तैधा सप्तवाहनः अमूर्तिरनघो अचिन्त्यो भयकृत् भयनाशनः अनुबृहत् कृशस्थूलो गुणबृहन्निर्गुणो महान् अप्तृतस्वत्रतस्वास्य ग्राध्वंशो वंशवर्धनः भारभृत् कथितो योगी योगीशः सर्वकामदः आश्रमः श्रमणः श्यामसुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डदमहितादमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्तः सत्यधर्मपरायणः अभिप्रायः प्रियार्हो अर्ह प्रियकृतप्रीतिवर्धनः विहाय सगतिर्ज्योति सुरुचिर्हुतभुग विभु रविर्विलोचनः सूर्य सवितारविलोचनः अहन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः अनिरविण्णः सदा महर्षि लोकधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृतः स्वस्ति स्वस्तिभुकः स्वस्ति दक्षिणः अरुद्रः कुण्डलिचक्रीरिक्तः
नम्योर्जितशासनः शब्दातिगः शब्दसः शिशिरः शर्वरीकरः अक्रूरप्येशलो दक्षो दक्षिणक्षमिणाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणसन्तो जीवनः पर्यवस्थितः अनन्तरूपो अनन्तश्रीजितमन्यो भयापहः चतुरश्रो गम्भीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गवः जननो जनजन्मादि भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊरध्वगः सत्पथाचारणः प्राणवः प्रणवः पणः प्रणानन् प्राणनिलयः प्राणभृतः प्राणजीवनः तत्रं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञन्यो यज्ञवाहनः यज्ञे यज्ञसाधनः यज्ञान्तप्रतः यज्ञभूमयमन्नवन्मादरेव च ब्रह्मयोनिस्वयं जातो वीकावस्सानदायुनः देवकीनन्दनः स्वशाक्षितिरशत्पापनाशनम् शम्भद्रं नन्दकी जगदीशार्ण्यदनमादनादरः रताम्बिपारिरक्षोभ्यः सर्वप्रहरणायुरः ॐ नमः इति